गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः। मृदोस्तु नप्ता मृदुधर्मकर्मणः प्राचीनभर्गिर्युवदौ सदत्रुदौ प्रचेदसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाङ्कुराणिव पितुःशुश्रूषानिरतस्य शासनात् भवत्तपस्या निरतादशापि ते वयोनिधिं पश्चिममेत्य तत्तडे सरोवरं सन्ददृशुर्मनोहरम् तदा भवत्तीर्थमिदं समागतो भवो भवत्सेवकदर्शनातृदः प्रकाशमासाद्य पुरः प्रचेदसाम् उभादिशद्भक्तसमस्तवस्तवम् स्तवं जपन्तममी जलान्तरे भवन्तमाशे विशदायुधं समाह भवत्सुखास्वादरसात् अमीश्वियान् बभूव कालो ध्रुवबन्धशीघ्रधा तभोभिरेषामधिमात्रवद्भिः संयज्ञहिंसा निरतोऽपि पावितः पिताभिदेषां गृहयातनारद प्रदर्शितात्मा भवदात्मतां ययौ कृपाफलेनैव पुरप्रचेदसां प्रकाशमाघापगतेन्द्रवाहनः विराजिचक्रातिभरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चिदत्युतिः प्रचेदसां धावत याचतामपि त्वमेव कारुण्यपरात्पराणताः भवत्पिचिन्तापि शिवाय ते हिनां भवत्पसौरुत्रनुदिश्च कामताः अवाप्य कान्तां तनयां महीरुहां तया रमत्वं दशलक्षवत्सरीं सुदोऽस्तु दक्षो ननु दक्षनाच्च मां प्रयास्यदेति न्यकतो मुतैव धान् तदस्य ते भूदलरोदिनस्तरून् कृदादहन्तो द्रिहिणेन वारिताः त्रिमैष दत्तां तनयामवाप्यतां त्वदुःखकालं सुखिनोऽपि रेमिरे अवाप्य दक्षं ससुतं कृतात्पराः प्रचेदसो नारदलप्तया धिया अवापरानन्दपतं तदावितः त्वमीशवातालयनाद पाहि माम्। गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः।